रुको, क्या आप भी उन लोगों में से हैं जो बिना विष्णु एकादश पढ़े दिन की शुरुआत करते हैं और फिर खराब किस्मत को कोसते हैं? नमो भगवते वासुदेवाय। अगर आप भगवान विष्णु के इन दिव्य नामों का स्मरण नहीं करते तो हो सकता है कि आप उस अद्भुत आध्यात्मिक शक्ति से वंचित रह जाए जो करोड़ों जन्मों के पापों को भी नष्ट करने की क्षमता रखती है। इस स्तोत्र में वर्णन है, जो व्यक्ति इन भगवान के 11 पवित्र नामों का स्वयं पाठ करता है या दूसरों से भी करवाता है, वह करोड़ों जन्मों के हजार पापों से भी मुक्त हो जाता है। तो अब प्रतीक्षा कैसी? इसे छोड़ देना तो कुबेर का खजाना त्याग देने जैसी बात होगी। अंत तक सुने, प्रतिदिन सुने। ऐसे रहस्यमयी और दिव्य स्तोत्र स्तुतियां हम आपके लिए लेकर आते रहते हैं, इसीलिए चैनल को सब्सक्राइब अवश्य कीजिएगा, वीडियो को अंत तक अवश्य देखें और वीडियो के अंत में विष्णवे नमः कमेंट करना न भूले। ऐसी रहस्यमयी स्तुति अपने संबंधी जनों से साझा अवश्य करें। आइए सुनते हैं विष्णु एकादश नाम स्तुति। ओम विष्णु एकादश नाम स्तुति। राम नारायणानंत मुकुंद मधुसूदन कृष्ण केशव कंसारे हरे वैकुंठ वामन इत्येकादश नामानि पठेद्यो पाठयेद्यतिः जन्मकोटि सहस्राणां पातकादेव मुच्यते। हरे मुरारे मधुकैटभारे गोपाल गोविंद मुकुंद शौरे यज्ञेश नारायण कृष्ण विष्णो निराश्रयं मां जगदीश रक्ष। राम नारायणानंत मुकुंद मधुसूदन कृष्ण केशव कंसारे हरे वैकुंठ वामन इत्येकादश नामानि पठेद्यो पाठयेद्यतिः जन्मकोटि सहस्राणां पातकादेव मुच्यते। हरे मुरारे मधुकैटभारे गोपाल गोविंद मुकुंद शौरे यज्ञेश नारायण कृष्ण विष्णो निराश्रयं मां जगदीश रक्ष। राम नारायणानंत मुकुंद मधुसूदन कृष्ण केशव कंसारे हरे वैकुंठ वामन इत्येकादश नामानि पठेद्यो पाठयेद्यतिः जन्मकोटि सहस्राणां पातकादेव मुच्यते। हरे मुरारे मधुकैटभारे गोपाल गोविंद मुकुंद शौरे यज्ञेश नारायण कृष्ण विष्णो निराश्रयं मां जगदीश रक्ष। राम नारायणानंत मुकुंद मधुसूदन कृष्ण केशव कंसारे हरे वैकुंठ वामन इत्येकादश नामानि पठेद्यो पाठयेद्यतिः जन्मकोटि सहस्राणां पातकादेव मुच्यते। हरे मुरारे मधुकैटभारे गोपाल गोविंद मुकुंद शौरे यज्ञेश नारायण कृष्ण विष्णो निराश्रयं मां जगदीश रक्ष। राम नारायणानंत मुकुंद मधुसूदन कृष्ण केशव कंसारे हरे वैकुंठ वामन इत्येकादश नामानि पठेद्यो पाठयेद्यतिः जन्मकोटि सहस्राणां पातकादेव मुच्यते। हरे मुरारे मधुकैटभारे गोपाल गोविंद मुकुंद शौरे यज्ञेश नारायण कृष्ण विष्णो निराश्रयं मां जगदीश रक्ष। राम नारायणानंत मुकुंद मधुसूदन कृष्ण केशव कंसारे हरे वैकुंठ वामन इत्येकादश नामानि पठेद्यो पाठयेद्यतिः जन्मकोटि सहस्राणां पातकादेव मुच्यते। हरे मुरारे मधुकैटभारे गोपाल गोविंद मुकुंद शौरे यज्ञेश नारायण कृष्ण विष्णो। निराश्रयं मां जगदीश रक्ष। राम नारायणानन्त मुकुन्द मधुसूदन कृष्ण केशव कंसारे हरे वैकुण्ठ वामन इत्येकादश नामानि पठेद्यो पाठयेद्यतिः जन्मकोटिसहस्राणां पातकादेव मुच्यते। हरे मुरारे मधुकैटभारे गोपाल गोविन्द मुकुन्द शौरे यज्ञेश नारायण कृष्ण विष्णो निराश्रयं मां जगदीश रक्ष। राम नारायणानन्त मुकुन्द मधुसूदन कृष्ण केशव कंसारे हरे वैकुण्ठ वामन इत्येकादश नामानि पठेद्यो पाठयेद्यतिः जन्मकोटिसहस्राणां पातकादेव मुच्यते। हरे मुरारे मधुकैटभारे गोपाल गोविन्द मुकुन्द शौरे यज्ञेश नारायण कृष्ण विष्णो निराश्रयं मां जगदीश रक्ष। राम नारायणानन्त मुकुन्द मधुसूदन कृष्ण केशव कंसारे हरे वैकुण्ठ वामन इत्येकादश नामानि पठेद्यो पाठयेद्यतिः जन्मकोटिसहस्राणां पातकादेव मुच्यते। हरे मुरारे मधुकैटभारे गोपाल गोविन्द मुकुन्द शौरे यज्ञेश नारायण कृष्ण विष्णो निराश्रयं मां जगदीश रक्ष। राम नारायणानन्त मुकुन्द मधुसूदन कृष्ण केशव कंसारे हरे वैकुण्ठ वामन इत्येकादश नामानि पठेद्यो पाठयेद्यतिः जन्मकोटिसहस्राणां पातकादेव मुच्यते। हरे मुरारे मधुकैटभारे गोपाल गोविन्द मुकुन्द शौरे यज्ञेश नारायण कृष्ण विष्णो निराश्रयं मां जगदीश रक्ष। राम नारायणानन्त मुकुन्द मधुसूदन कृष्ण केशव कंसारे हरे वैकुण्ठ वामन इत्येकादश नामानि पठेद्यो पाठयेद्यतिः जन्मकोटिसहस्राणां पातकादेव मुच्यते। हरे मुरारे मधुकैटभारे गोपाल गोविन्द मुकुन्द शौरे यज्ञेश नारायण कृष्ण विष्णो निराश्रयं मां जगदीश रक्ष। ॐ शान्तिः शान्तिः शान्तिः।